कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान। ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं शं तं तं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं तं भवैनीरै क्षीरवादिरूपितै स्नप्यामि सुजन्माप्ताञ्जनान् सर्वार्थसिद्धितान्। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति स्वा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति सा। सकल भुवननाथं तद् जिनेन्द्रं सुरेन्द्रै रविष्टमाप्तं स्नातकं स्नाप्य यद्विश्वाराधना प्रभात भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलिनिस्नापमिति स्वाहा। ॐ ह्रीं रं सुंदर शरीर विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं सुगंधित बपु विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं स्वेदरहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं मलमूत्ररहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं हितमित वचन सहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं अतुलबल विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं श्वेतरक्त विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं अष्टाधिक सहत लक्षण विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं समचतुः संस्थान विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं आकाशगमन विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं वज्रशम नारसनन विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं सुवीक्षिता विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं चतुर्मुख विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं दयादृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं उपसर्ग रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं कमलाहार रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं संपूर्ण कला विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं नक्केश वृद्धि रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं अपलक दृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं छाया रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं सर्वभाषा विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं मैत्री भाव विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं दिशा निर्मलता विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं निर्मल आकाश विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं सर्व ऋतु फलित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं निर्मल भूमि विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं स्वर्ण कमल विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं सुगंधित पवन विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं जयध्वनि विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं गंधोदक वृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं कंटक विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं पंच आश्चर्य विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं धर्म चक्र विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं अष्टमंगल विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं सिंहासन विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं भामंडल विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं छत्रत्र विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं चतुष्षष्टि चामर विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं पुष्पवृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं दुन्दुभि विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ओम ह्रीं अरम दिव्य ध्वनि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। गणेश स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अनंत सुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अनंत बल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अवधि ज्ञान बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम मन प्रज्ञान बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम केवल ज्ञान बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम कोष्ठ उद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम सभिन्न स्रोतत्व बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम दूर स्वादित्य बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम दूर स्पर्शत्व बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम दूर घ्राणत्व बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम दूरदर्शित्व बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम दूर श्रमणत्व बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम दस पूर्वत्व बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अष्टांग महानिमित्त बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम प्रज्ञाशम बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम प्रत्येक बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम बाधित बुद्धिरिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अणिमा विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं लघ्वा विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं लघ्वा विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। ह्रीं प्राप्ति विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम पराक्रम विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम ईशत्व विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम भाषित्व विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अप्रतिघात विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अंतर्ध्यान विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अर कामरूप विक्रियारिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अर मेघधारा चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं तंतु चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं ज्योतिष चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम नवस्थलगामी चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम जल चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं जंघा चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम फल पुष्प चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अग्निधूम चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। बदलने श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम ज्योतिष चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम मरु चाणिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अग्रतप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं दीप्ति तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम तप्त तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम महातप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम घोर तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम घोर पराक्रम तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अघोर ब्रह्मचर्य तप श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम मनवचन गायत्री बलुद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम अमोर्ष अशुषिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम छल अशुषिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम जल्ला अशुषिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं विप्रुष अशुषिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम सर्व अशुषिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम मुख निर्विसृद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम दृष्टि निर्विसृद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। श्रीद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम दृष्टि विसृद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम क्षीर स्राविरसिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम मधुस्राविरसिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम अमृतस्राविरसिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम सर्पी स्राविरसिद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम अक्षीण महानसृद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम अक्षीण महानसृद्युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरम अक्षीण महालैरिद्धियुक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम। श्रीं क्लीं ऐं अर्हं वं मम हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमरुते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडय खंडय जय जय दय दय पच पच पाचय पाचय। ओम नमो हरम झम झीम छीम हम शा झम वम रा या शा छाम छीम छूम छे छै छोम शोम छम छा छीम ह्राम ह्रीं ह्रूं ह्री ह्रौ ह्रूं ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमरुते भगवते श्रीमते। ठाटा श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वायुष्माकं कार्यसिद्धार्थं सर्वमार्थं श्रीमद्भगवत् अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान आदेश जी, श्रीमती शशिबाला जी, नितेश जी, भावना जी, अर्णव जी, नमिष्का जी, निवेश जी, नेहा जी, आहान जी, आरजा जी, जतिन जी, पार जी, मेघा जी, प्रीति जी, आहरी जी, जतिन जी, ईरा जी, निशी जी, हार्दिक जी, बिहान जी, जैन समाज नजफगढ़ दिल्ली परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ श्रीमान नीरज जैन, श्रीमती अंशु जैन, आतिश जैन, पर्व जैन, आगरा निवासना पूरे परिवार के लिए मंगलमय शुभकामना। जय प्रकाश जी जैन जन्मदिन की बहुत बहुत मंगलमय शुभकामना। जय प्रकाश जी के जन्मदिन की मंगलमय शुभकामना। निर्मला जी, पुष्पा विवाह मंगलमय। श्री राखी जी, मीतू जी, रितु जी, अलवर परिवार के लिए शुभकामना। श्रेष्ठ शशि जैन, नितिन जैन, चंदा जैन, प्रेम जैन, सीमा जैन, अन्या जैन, हिसार निवासना पूरे परिवार के लिए मंगलमय शुभकामना। शशि जी के लिए मंगलमय हिसार परिवार की शुभकामना। उमेश कुमार जी, सुशीला भाई जी जैन विवाह वर्षगांठ की मंगलमय शुभकामनाएं। सतीश जी, सागर निवासना, उमेश जी, सुशीला जी की विवाह वर्षगांठ मंगल शुभकामना। श्रेष्ठ माणक चंद जी, गौरव जी, प्रीति जी, परब जी, अदिति जी जैन जयपुर परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ श्रीमा सुधा जी, शरद जी परिवार सतना परिवार शुभकामना। पूजा जी, पत्नी अमित कुमार जी, कुशाल जैन समस्त परिवार दिल्ली के लिए शुभकामना। डॉक्टर मेघा जैन, डॉक्टर रोहित जैन, अभव्य जैन, अलवर परिवार के लिए शुभकामना। राजुल जी, पत्नी संदीप जैन, तनुज जैन, तेजी जैन समस्त परिवार भोपाल के लिए शुभकामना। अचिंत, सुचेता, मयंक, प्रिंसी, एसानी, अमित, सलोनी, अत्सर, आरुषि जैन दिल्ली परिवार शुभकामना। विजेता जैन के जन्मदिन की बहुत बहुत शुभकामना। नीता जैन, श्रुति जैन, नोएडा निवास, अतुल कुमार जी पुत्र अनिल कुमार जी जैन फरीदाबाद परिवार की शुभकामना। प्रमिला जैन सिंह पत्नी प्रताप जी सिंह समर्पण भुवनेश्वर उड़ीसा परिवार शुभकामना। समस्त तीर्थरक्षक गोरक्षक विधान करता वर्ग मंगल शुभकामना। श्री शांति भट्टारक पावन प्रसाद सद्धर्म श्री वलायु ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म सस्य पर स्वर्ग प्रसंतुना। ओम वृषवाद श्री वर्धमान पर्यंत चतुर्विंशति अनंत भगवंता सर्वज्ञ परमंगल नाम दिया समस्त शांतिरा परिवारी मित्र च सिद्ध्यं तनवंतु सद्धर्म कार्य मित्र च सिद्ध्यं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् पासितंगरा श्रीमद रत्नातिरूपाय दिव्य तेज मूर्त प्रभा मंडल मंडिता द्वादश गण सतानंद चतुष्ट सहिताय समोसरण के बल ज्ञान लक्ष्य सुभिताय अष्टादश दोष रहिताय षड्चत्वार गुण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मनि परम सुखाय त्रिलोक में व्याप्त अनंत संसार चक्र परिवर्तन अनंत ज्ञान दर्शन भी सुखदाय त्रिलोक विशंकराय सत्य ज्ञान ब्रह्मण भरत फणा मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर्संग उपसर्ग विनाशनाय घाति कर्म शंकराय अजरा अस्माकम समस्त सांतारा परिवार श्रावक श्रेष्ठ श्रीमान आदेश जी जैन, श्रीमती शशिबाला जी, नितेश जी, भावना जी, अर्णव जी, निमिष्का जी, निवेश जी, नेहा जी, आहन जी, अर्जा जी, जतिन पार जी, मेघा जी, प्रीति जी, आर्य जी, हार्दिक जी, बिहान जी, जतिन जी, ईरा जी, निशी जी समस्त निजामगढ़ दिल्ली परिवार शुभकामना। श्रेष्ठ श्रीमान नीरज जी, श्रीमती अंशु जी, आदित्य जी, पर्व जी, आगरा परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ जयप्रकाश जी को जन्मदिन की बहुत बहुत मंगलमय शुभकामना। निर्मला जी, पुष्पा, राखी जी, मीतू जी, रितु जी, अलवर परिवार शुभकामना। शशि जी, नितिन जी, जयचंदा जी, प्रेम जी, सीमा जी, अन्य जी, हिसार परिवार के लिए बहुत बहुत मंगल। उमेश कुमार, सुशीला जी के जन्मदिन की मंगलमय शुभकामना। सतीश जी, सागर निवासना पूरे परिवार के लिए मंगल। मानव चंद जी, गौरव जी, प्रीति जी, पर्व जी, अतिथि जी, आदित्य जी, जयपुर परिवार के लिए समस्त तीर्थरक्षक गोरक्षक विधान करता जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनकी शुभकामना। किसी पर रोगी दुखी किसी प्रकार से कष्ट में शीघ्र साथ की मंगल कामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञान दर्शन समस्त परिवार के लिए मंगल कामना। व्याधिम घिनंतु व्याधिम घिनंतु व्याधिम घिनंतु। श्री जिन विश्वस्माकं सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमर्ते भगवते प्रक्षिणा सिद्धस्कमशा दिव्य तेज मूर्ताय नमः। श्री शांतिनाथाय शांतिकराय सर्व विघ्न प्रणाशनाय सर्वपुत्र विनाशनाय सर्पर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांतिकराय ओम ह्राम ह्रीं ह्रूं ह्रौं राशे नमः। मम सर्वविघ्न शांतिं कुरु कुरु मत्तुष्टिं कुरु कुरु सपुष्टिं कुरु कुरु स्वाहा। मम कामं प्रतिकामं हरिकामं पापं वैरं च हानि बाह्य भयं सर्व शत्रु विघ्नं सर्वोपसर्ग सर्वविघ्नं राजभयं सर्व दुष्ट भयं सर्व सिंहादि भयं ग्रह भयं सर्व व्याधि डाम्रं च सर्व परिमंत्रं सर्व आत्मघातं परघातं च सर्व शूल रोगं कुक्ष रोगं अक्षि रोगं शरीर रोगं जर रोगं हृदय रोगं मधु रोगं कर्ण रोगं पंकज रोगं कैंसर रोगं लंपी रोगं समस्त रोगं च सन्नर्मारि सर्व गजस्सु गो महिष्मारि सर्वासधान विचित गोल पत्र पुष्प फलमारि सर्व अष्टमारि सर्व कुरूर वैताल साकनी डाकनी भयानि सर्व वेदनीयम सर्व मोहनीयम सर्व आसमारि। अस्माकं श्रावक श्रेष्ठ आदेश जी, श्रीमती शशिबाला जी, नितेश जी, भावना जी, अर्णव जी, नमस्कार जी, निवेश जी, नेहा जी, आहन जी, आर्जव जी। जी, जतिन जी, पारजी, मेघा जी, प्रीति जी, हरि जी, हार्दिक जी, बेहान जी, जतिन जी, ईरा जी, निशा जी, निशी जी, समस्त परिवार दिल्ली की शुभकामना। श्रेष्ठी नीरज जी, अंशु जी, आदित्य जी, परी जी, समस्त परिवार के सुख शांति समृद्धि आरोग्यता की मंगलकामना, व्यापार वृद्धि की बहुत बहुत मंगलमय शुभकामना पूरे परिवार के लिए। श्रेष्ठी जयप्रकाश जी जैन जन्मदिन की मंगलमय शुभकामना। निर्मला जी, पुष्पा जी, राखी जी, रितु, मीतू जी, रितु जी, अलवा शशि जी, नितिन जी, चंदा जी, प्रेम जी, सीमा जी, अनन्या जी, हिसार परिवार शुभकामना। उमेश जी, सुशीला जी की विवाह वर्षगांठ की मंगल शुभकामना। सतीश जी, सागर परिवार शुभकामना। माणक चंद जी, गौरव जी, प्रीति जी, पर्व जी, आदित्य आदित्य जी, जयपुर परिवार के लिए मंगल शुभकामना। अशुभ करजन दुखाने, अशुभ करजन दुखाने, अशुभ करजन दुखाने, दुष्ट अंकतान मंत्र तंत्र दृष्टि मिष्टि छल सिद्ध दोषान सर्व दुष्ट देव दाना भिन्न नहसिंह दोषान सराष्ट्रकली नाग जनित विषाने त्रिस्थावर जंगम रसिक सर्पादिक दोषान सर श्रेयांशपुत्र के दोषान पर जन ज्ञानोदित्य छितनारी रस परिषदार्थम जगत परिषदार्थम समझ निर्वाण काना सन्नत संपन्नार्थम चक्रम विक्रम सत्य तेज बल शौर्य शांति पूरा पूरा सर जीवानंद सर जनानंद सर भव्यानंद सर गोकुलानंद सर राजानंद सर ग्राम नगर खेट करवट मट्ट पत्तणु संभानंद सर्वानंदनम कुरु स्वाहा। यस्सुखम त्रिश्लोकेषु व्याधि वृषम भरतम अभ्यम चरण सहस्रस्तु बुधेते। श्री शांतिरस्तु, क्षेमस्तु, जयस्तु, नित्यम आरोग्यमस्तु, समस्तांतर परिवल मंगलम तुष्टिरस्तु, पुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, दीर्घायुरस्तु, कुल गोत्र धन्नानि सदा सन्तु, सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याय नमो हृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याय नमो हृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याय नमो हृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याय नमो हृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याय नमो हृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याय नमो हृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याय नमो हृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याय नमो हृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मरमस्य विद्याय नमो हृन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। आयुर्विलासं सकल सुखफलवल्पं धीरं धीरं सर्वचिकित्सितं सिद्धिं वृद्धिं समृद्धि प्रदे दुर्दुच्चे प्रतापं कांतिं शांति समाधि वृत्तिता जत्मां उत्मां शांतिधारा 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 संपूजकानां प्रतिपालकनं समान तपोधनानां देशस्य राष्ट्रपुरस्य राज्ञा करोतु शांति भगवत जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महा अतिशयकारी तीर्थ क्षेत्र नारेली जी, अजमेर, राजस्थान।